हरि ओम नमः साम्ब सदाशिवाय चंद्रचूड़ाय नमः। ओम रत्नैकल्पितमासनं हिमजले स्नानं च दिव्याय नानारत्नविभूषितं मृगमुदा मोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्रचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं रोजता सौवर्णे नवरत्नखण्डचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानाम् अयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं तम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रचामरयोजुगं व्यजनकं चारसकं निर्मलं वीणाभिरुदङ्गकाहकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणते स्तुतिर्बहुविधा हि तत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां ग्रहणं प्रभो आत्मा तु गिरिजामतिः सहचरा प्राणः शरीरं गृहं पूजादिविषयपभोगरचना निद्रा समाधिस्थितिः सञ्चारपरयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाविरो यद्यत्कर्म करोमि तत्क्षीरं सम्भूतवाराधनम् करचरणं कृतं वा कायं कर्मजं वा श्रवणमयं जं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो।